ओम श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री वेदपुरुषाय नमः। ओम कर्म ब्रह्मस्वरूपिणे नमः। वेद पौरोहित्य कर्मकांड विद्याशाखायाम् अस्माभिः दीपपूजनं शंखघण्टयोः अभ्यर्चनञ्च प्रधानदेवतायाः पूजनात् प्राक् प्रस्तूयते विधीयते च। तत्र दीपपूजनं देवतायाः दक्षिणभागे तथा च वामभागे अस्माभिः प्रधानदेवतायाः पुरस्तात् दीपद्वयं स्थाप्यते। घृतदीपो भवेत् दक्षे तैलदीपस्तु वामतः, सितवर्तियुतो दक्षे रक्तवर्तिस्तु वामतः। अतः घृतदीपस्य दक्षिणभागे एवं वामभागे उत्तर दिशि अस्माभिः तैलदीपः तत् अस्माकं पक्षे भविष्यति। देवतायास्तु दक्षिणभागे घृतदीपः इति तु देवतायाः विधिं संस्मृत्य अस्माभिः कर्म क्रियते। देवतायाः दक्षिणभागे घृतदीपः एवं वामभागे तैलदीपः। सितवर्तियुतो दक्षे रक्तवर्तिस्तु वामतः भवति इति। तत्र दीपप्रज्वालनार्थम् अस्माभिः मन्त्रस्य प्रयोगः विधीयते। हरिः ॐ अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा, सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा, अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा, सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा, ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा इति मंत्रेण दीपं प्रज्वाल्य ओम दीपाधिष्ठात्रिदेवतायै नमः सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि इति उभयोः पक्षयोः दीपानां पूजनं कृत्वा शंखघण्टयोः अभ्यर्चनम् अस्माभिर्विधीयते। शंखस्य पूजनं कथं क्रियते? शंखं चन्द्रार्कदैवत्यं वरुणं चाधिदैवतं, पृष्ठे प्रजापतिं विद्यादग्रे गंगा सरस्वती, त्रैलोक्ये यानि तीर्थानि वासुदेवस्य चाज्ञया, शंखे तिष्ठन्ति विप्रेन्द्रा तस्मात् शंखं प्रपूजयेत्। हरिः ॐ अग्निरेरेखिः पवमानः पाञ्चजन्यः पुरोहिताः तमीमहे महागयं उपायामग्रहीतोऽस्यग्नायेतु वा वर्चसा एक तेजो निरग्नायेतु वा वर्चसे। ओम भूर्भुवः स्वः शंखाधिष्ठात्रिदेवतायै वासुदेवाय नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि इति शंखार्चनं कृत्वा तत्र घण्टायाः पूजनं क्रियते। तत्र यदि भगवतः साम्ब सदाशिवस्य प्रधानदेवतारूपेण पूजनं विधीयते तर्हि तत्रास्माभिः घण्टास्थित वृषभस्य पूजनं क्रियते। यदि भगवतः नारायणस्य पूजनम् अस्माभिः क्रियते तदा तत्र घण्टायां गरुडस्य पूजनम् अस्माभिः विधीयते। तत्र घण्टायाः आगमार्थं तु देवानां गमनार्थं तु रक्षसां घण्टानादं प्रकुर्वीत पश्चात् घण्टां प्रपूजयेत्।
हरिः ॐ मा सुपर्णोऽसि गरुतमां स्त्रीवृत्ते शिरोगायतरं चक्षुर्बृहद्रथन्तरे पक्षौ स्तोम आत्मा छन्दागुषियङ्गानि जजुमुखि नाम सामते तनुर्वाम देव्यञ्जयाय यज्ञेयं पुच्छन्धिष्ण्याः शफाः सुपर्णोऽसि गरुतमान् दिवं गच्छ सुवाह पत ॐ भूर्भुवः स्वः घण्टास्थिताय गरुडाय नमः अथवा घण्टास्थिताय वृषभाय नमः सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि इति प्रधानदेवतायाः पुरस्तात् शङ्खघण्टयोः अभ्यर्चनम् अस्माभिः विधीयते। आगमार्थं तु देवानां गमनार्थं तु रक्षसां देवानाम् आह्वाहनकर्मणि अस्माभिः घण्टावादनं क्रियते। तत्र गमनार्थं तु रक्षसां ये विघ्नकर्तारः भवन्ति तेषां विनाशाय घण्टानादम् अस्माभिः क्रियते। शङ्खे तु भगवतः पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्खः प्रचोदयात्। शङ्खे जलपूरणम् अपि अस्माभिः मन्त्रैः क्रियते। शङ्खे जलपूरणं शङ्खं चन्द्रार्कदैवत्यं शङ्खस्य चलो देवते शङ्कर्तेते शङ्खं चन्द्रार्कदैवत्यं वरुणं चाधिदैवतं तस्य शङ्खस्य वरुणः अधिदेवतारूपेण तत्र विद्यते। वरुणं च अधिदैवतं पृष्ठे प्रजापतिं विद्यात् पृष्ठे पृष्ठभागे प्रजापतिं जानीयात् पृष्ठे प्रजापतिं विद्यात् अग्रे गंगा सरस्वती शङ्खस्य अग्रभागे गंगा च सरस्वती च तिष्ठति अग्रे गंगा सरस्वती। एवं प्रकारेण अस्माभिः शङ्खघण्टयोः समभ्यर्चनं क्रियते। तदनन्तरं प्रधानदेवतायाः पूजनार्थम् अस्माभिः प्रक्रिया समारभ्यते। ओम।